असृण्मुखो रुधिरेणाव्यक्तः यमस्य दूतश्वपाद्विधावसी गृद्धः सुपर्णः गुणपन्निषेवसे यमस्य दूतः प्रहितो भवस्य चोभयोः यदेतद्बृहसो भूत्वा वाग्देव्यभिरायसि विषन्तम् मेऽभिराय तम् मृत्यो मृत्यवेनया सात्यार्तिमाच्छतु सक्रमासता वृद्धिपरिमितयतस्कामाः ते ब्रुवन् यन्नः प्रथमं यशरिच्छात् सर्वेषाम् नस्तः सहासदिवि तेषाम् कुरुक्षेत्रम् वेदिरासीत् तस्यैखाण्डवो दक्षिणार्थासीत् तूर्णमुत्तरार्थः परीणर्जघनार्थः मरव उत्तरः तेषाम् मखम् वै नमयसार्चते अन्यकामयथा तेनापाक्रामते तम् देवा अन्वायन् यशो वरुरुत्समानाः तस्यान्वागतस्य सव्याद्धनुरजायत दक्षिणादिशवः तस्मादिषु धन्वम् पुण्यजन्म यज्ञजन्मा हि तमेकम् सन्तम् बहवो नाभ्यदृष्टवन् तस्मादेकमिषु धन्विनम् बहवो निषु धन्वानाभिदृष्टवन्ति सोऽस्मयत एकम् आसन्दम् बहवो नाभ्यधरिषु शुरिति तस्य सुष्मियानस्य तेजोपाक्रामते तद्देवा ओषधि शून्यमृजः ते श्यामाका अभवन् स्मयाकावैनामैते तत्स्मयाकानाविस्मयाकत्वम् तस्माद्दीक्षितेनाभिदृष्ट्य स्मेतव्यम् तेजसो धृत्यै सदनः प्रतिष्ठभ्याधिष्ठते ता उपरीका ब्रुवन्वरम् वृणामहै अथवा इमौ रन्धयाम यत्र क्वजघनाम तदपोऽभितृणदानेति तस्मादुपरीका यत्र क्वजघनन्ति तदपोऽभितृन्दन्ति वारे पृथग्दिस्यासाम् तस्य ज्यामप्यादन् तस्य धनुर्विप्रवमाणकम् शिर उदवर्तयते तद्यावा पृथिवी अनुप्रावर्तत यत्प्रावर्तत तत्प्रवर्ग्यस्य प्रवर्ग्यत्वम् यथा इत्यपदते तद्धर्मस्य धर्मत्वम् महतो वीर्यमपत्तयति तन्महावीरस्य महावीरत्वम् यदस्याः समभरन् तत्सम्राज्यः सम्राट्टम् सत्यस्तुतम् देवतास्तेधाभ्यगृह्णत अग्निः प्रातः सवनम् इन्द्रो माध्यम् दिनकम् सवनम् विश्वे देवास्तृतीयसवनम् तेनापजीर्णा यज्ञेन यजमानाः नासिषो वारुन्धत अशुभर्गम् लोकमजयन् ते देवा अश्विना बभ्रुवन् भिषयो वैस्थः इदम् यज्ञस्य शिरः प्रतिधत्तमिति तावब्रूताम् वरम् वृणावहै ग्रह एव नावत्राभिगृह्यतामिति ताभ्यामेतमाश्विनवगृह्णन् तावेतद्यज्ञस्य शिरः प्रत्यधत्ता यत्र वर्ग्यः तेन ससीर्णा यज्ञेन यजमानाः अवासिषो रुन्धत अभिषुवर्गम् लोकमजयन् यत्र वर्ग्यम् प्रवृणक्ति यज्ञस्यैव दक्षिणः प्रतिदधाति तेन ससीर्णा यज्ञेन यजमानः अवासिषो रुन्धे अभिषुवर्गम् लोकम् जयति अस्मादेव आशिनः प्रवया इव यत्र वर्ग्यः सावित्रम् जुहोति प्रसूत्यै चतुर्गृहीतेन जुहोति चतुष्पादः पशवः पशूनेवावरुन्धे ततस्रोदिशः दिक्ष्वेव प्रतिष्ठति छन्दागम् विदेवेभ्योपाक्रामन् नवो भागानि हव्यम् वक्ष्याम इति
तेभ्येतच्चतुर्गृहीतमधारयन् पुरोणवाक्यायै याज्यायै देवतायै वषट्काराय यच्चतुर्गृहीतम् जुहोति छन्दायस्येव तत्प्रेणादि तान्यस्य प्रीतानि देवेभ्यो हव्यम् वहन्ति ब्रह्मवादिनो वदन्ति होतव्यमदीक्षितस्य गृहा येन होतव्यामिति हविर्वैदीक्षितः यज्जुहुयात् हविष्कृतम् यजमानमग्नौ प्रदध्यात् यन्न जुहुयात् यज्ञपरुरन्तर्यात् यजुरेव वदेत् न हविष्कृतम् यजमानमग्नौ प्रदधाति न यज्ञपरुरन्तरेति गायत्री छन्दागस्यत्यमन्यता तस्यैव षट्कारोऽभ्ययजिरोऽगिरत् तस्यैत्वेधारथः परापदत् पृथिवीमर्धः प्राविशत् पशोनर्धः यः पृथिवीम् प्राविशत् सकदिरोऽभवत् यः पशून् सोजाम् यत्खादर्यभ्यर्भवति छन्दसामेव रसेन यज्ञस्य शिरः समर्भरति यदौदुम्बरी ऊर्ध्वा उदुम्बरः ऊर्जैव यज्ञस्य शिरः सम्भरति यद्वैणवी तेजो वै वेणुः तेजसैव यज्ञस्य शिरः सम्भरति यद्वैतङ्गति भा एवावरुन्धे देवस्य त्वासविदुः प्रसवैत्यभ्रिमादत्ते प्रसूत्यै अश्विनोर्बाहुभ्यामित्याह अश्विनौ हि देवानामध्वर्यो आस्ता पूष्णो हस्ताभ्यामित्याह यत्यै वज्रैव वा एषा यदभ्रिः अभ्रिरसिनारिरसीत्याह शान्त्यै अभ्यरगर्देवेभ्य इत्याह यज्ञो वाध्वरः यज्ञगर्देवेभ्य इति वा वै ददाह उत्तिष्ठ ब्रह्मणस्पत इत्याह ब्रह्मणैव यज्ञस्य शिरोच्चैः प्रैदु ब्रह्मणस्पतिरित्याह प्रेत्यैव यज्ञस्य शिरोच्छैः प्रदेव्येतु सूनृतेत्याह यज्ञो वै सूनृताः अच्छा वीरन्नर्यम् भङ्गिराससमित्याह पान्तो हि यज्ञः देवा यज्ञम् नयन्तु न इत्याह देवानेव यज्ञनियः कुरुते देवी द्यावा पृथिवी अनुमेमकम् सामित्याह आभ्यामेवानुमतो यज्ञस्य शिरः सम्भरति वृद्ध्यासमध्यमखस्य शिर इत्याह यज्ञो वै मखः वृद्ध्यासमध्य यज्ञस्य शिर इति वा वै ददाह मखायत्वा मखस्यत्वा शीर्ष्ण इत्याह निर्दिश्यैनद्धरति त्रिधरति त्रय इमे लोकाः येभ्येव लोकेभ्यो यज्ञस्य शिरः सम्भरति तूष्णीम् चतुर्थसंहरति अपरिमिता देव यज्ञस्य शिरः सम्भरति मृत्खनादग्रे हरति तस्मान् मृत्खनकरण्यतमः यज्ञग्रासीरित्याह अस्यामेवाशम् वट्कारम् यज्ञस्य शिरः सम्भरति ऊर्जम् वा एतकम् रथम् पृथिव्या उपवीता उद्विहन्ति यद्वल्मीकमपासम् भारो भवति ऊर्जमेव रथम् पृथिव्या अवरुन्धे अथो श्रोत्रमेव श्रोत्रज्ञेत पृथिव्याः यद्वल्मीकः अपधिरो भवति य एवम् वेद इन्द्रो वृत्राय वज्रमुदयच्छते स यत्र यत्र पराक्रमद तन्नाध्रियत सपूतीकस्तम्बे पराक्रमद सोऽध्रियत सोऽब्रवीत् पूतिम् वै मेधा इति तदोदीकानामोदीकत्वम् यदोदीका भवन्ति यज्ञायैवोतिम् दधति अग्निजासि प्रजापतेरेत इत्याह य एव रसः पशून् प्राविशते तमेवावरुन्धे पञ्चैते सम्भारा भवन्ति पाङ्गो यज्ञः यावानेव यज्ञः
तस्य शिरः सम्भरति यद्ग्राम्याणाम् पशूनाम् चर्मणा सम्भरेत् ग्राम्यान् पशून् चिरार्पयेत् कृष्णाजिनेन सम्भरति आरण्यानेव पशून् चिरार्पयति तस्मात् समावत्पशूनाम् प्रजायमानानाम् आरण्याः पशवः कनीयागुंसः शुचाकृताः लोमतः सम्भरति अथोऽप्यस्य मेध्यम् परिगृह्यायन्ति रक्षसामपहत्यै बहवो हरन्ति अपतिमेवास्मिन् दधति उद्धते सिकतो भोक्ते परिश्रुते निदधति शान्त्यै मदन्तिभिरुपसृजति तेज एवास्मिन् दधाति मधुत्वा मधुरा करोत्वित्याह ब्रह्मणैवास्मिन् तेजो दधाति यद्ग्राम्याणाम् पात्राणाम् कपालैः स्वगम् सृजेत् ग्राम्याणि पात्राणि सुजार्पयेत् अर्मकपालैः स्वगम् सृजति एतानि वा अनुपजीवनीयानि तान्येव सुजार्पयति शर्कराभिः स्वगम् सृजति धृत्यैः अथो छन्दाय अजरो वै स्वगम् सृजति एषा वाग्ने प्रिया तनोः यदजा प्रियैवैनन्दनुवासकम् सृजति अथो तेजसा कृष्णाजिनस्य लोमभिः सकम् सृजति यज्ञो वै कृष्णाजिनम् यज्ञेनैव यज्ञकम् सकम् सृजति परिश्रुते करोति ब्रह्मवर्चसस्य परिगृहीत्यै न कुर्वन्नभिप्राण्यात् यत् कुर्वन्नभिप्राण्यात् प्राणान् सुचार्पयेत् अपहाय प्राणिति प्राणानाम् गोपीठाय न प्रवर्ग्यम् च युज्यम् चान्तरेयात् यदन्तरेयात् दुश्चर्मा स्यात् तस्मान्नान्तराय्यम् आत्मनो गोपीठाय वेणुना करोति तेजो वै वेणुः तेजप्रवर्ग्यः तेजसैव तेजः समर्थयति मखस्य शिरोऽसीत्याह यज्ञो वै मखः तस्यैतच्छिरः यत्प्रवर्ग्यः तस्मादेव माः यज्ञस्य पदे इत्याह यज्ञस्येते पदे अथो प्रतिष्ठित्यै गायत्रेण त्वा छन्दसा करोमीत्याह छन्दोभिरेवैनम् करोति तीर्थिम् करोति त्रयैमे लोकाः येषाम् लोकानामाप्त्यै छन्दोभिः करोति वीर्यम् वै छन्दांसि वीर्येणैवैनम् करोति यजुषाभिलम् करोति व्यावृत्यै इयन्तम् करोति प्रजापतिना यज्ञमुखेन संविदम् इयन्तम् करोति यज्ञपरुषा संविदम् इयन्तम् करोति एतावद्वै पुरुषे वीर्यम् वीर्यसंविदम् अपरिमितम् करोति अपरिमितस्यावरुद्ध्यै परिग्रीवम् करोति धृत्यै सूर्यस्य हरसा श्रायेत्याह यथा यजुरेवैतते अश्वशकेन धूपयति प्राजापत्यो वाश्वस्य योनित्वाय अश्वस्य निष्पदसीत्याह असौ वा आदित्यो वृषाश्वः तस्य छन्दागम् च निष्पदे छन्दोभिरेवैनम् धूपयति अर्चिषेत्याह तेज एवास्मिन् दधाति वारुणोऽभीद्धः मैत्र्यो वै विशान्ति सिद्ध्यैत्येत्याह यथा यजुरेवैतते सवितोद्भवत्वित्याह सवितप्रसूदयेवैनम् ब्रह्मणा देवताभिरुद्भवति अपद्यमानः पृथिव्यामाशादिश आपृणेत्याह तस्मादग्निः सर्वादिशो न विभाति उत्तिष्ठ बृहन्भवोऽर्थस्तिष्ठ ध्रुवस्त्वमित्याह प्रतिष्ठित्यै ईश्वरो वा एषोऽन्धो भवितोः यस्प्रक्षुष्यमन्वीक्षते सूर्यस्य त्वा चक्षुषान्वीक्षयित्याह
चक्षुषो गोपीठाय ऋजवे त्वा साधवे त्वा सुक्षित्यै त्वा भूत्यै त्वेत्याह यं वा ऋजुः अन्तरिक्षकं साधु असौ सुक्षितिः दिशो भूतिः इमामेवास्मै लोकान् कल्पयति अथो प्रतिष्ठित्यै इदमहममुष्यायणम् विशा पशुभिर्ब्रह्मवर्चसेन पर्यूहामीत्याह विषैवैनम् पशुभिर्ब्रह्मवर्चसेन पर्यूहति विषेति राजन्यस्य ब्रूयात् विषैवैनम् पर्यूहति पशुभिरम्बैष्यस्य पशुभिरेवैनम् पर्यूहति असुर्यम् पात्रमणाच्छिन्नम् आच्छृणत्ति देवस्त्रागः अजक्षीरेणाच्छृणत्ति परमम् वा एतत्मयः यदजक्षीरम् परमेणैवैनम् वयसाच्छृणत्ति यजुषा व्यावृत्यै छन्दोभिराच्छृणत्ति छन्दोभिर्वा एष क्रियते छन्दोभिरेव छन्दादिस्याच्छृणत्ति शृण्डिवाचमित्याह वाचमेवावरुन्धे शृण्ढोर्जमित्याह ऊर्जमेवावरुन्धे शृण्ढिहविरित्याह हविरेवागः देवपुरस्करसख्या संवेत्याह यथा यजुरेवैदते ब्रह्मन् प्रचरिष्यामोहोदर्घर्ममभिष्टुहीत्याह एष वा एतरिहि बृहस्पतिः यद्ब्रह्मा तस्मा एव प्रतिप्रोच्य प्रचरति आत्मनो नार्त्यै न्यायत्वामखायत्वेत्याह एता वा एतस्य देवताः ताभिरेवैनम् समर्थयति मदन्तीभिर्प्रोक्षति तेज एवास्मिन् दधाति अभिपूर्वम् रोक्षति अभिपूर्वमेवास्मिन् तेजो दधाति त्रिप्रोक्षति त्र्या वृद्धियज्ञः अथो मेध्यत्वाय होतान्वाः रक्षसामपहत्यै अनवानम् प्राणानागम् सन्दत्यै त्रिष्टुभः सदीर्गायत्रीरिवान्वाः गायत्रो हि प्राणः प्राणमेव यजमाने दधाति सन्दतमन्वाः प्राणानामन्नाद्यस्य सन्दत्यै अथो रक्षसामपहत्यै यत्परिमितानुब्रूयात् परिमितमवरुन्धीत अपरिमितान्वाः अपरिमितस्यावरुद्ध्यै शिरो वा एतद्यज्ञस्य यत्प्रवर्ग्यः ऊर्मुञ्जाः यन्मौञ्जो वेदो भवति ऊर्जैव यज्ञस्य शिरः समर्थयति प्राणाहुतिर्जुहोति प्राणानेव यजमाने दधाति सप्तजुहोति सप्तवीर्यः प्राणाः प्राणानेवास्मिन् दधाति देवत्वासवितामध्वानक्वित्याह तेजसैवैनमनक्ति पृथिवीम् तपसस्त्रायस्ते हिरण्यमुपास्यति अस्या अनतिदाहाय शिरो वा एतद्यज्ञस्य यत्प्रवर्ग्यः अग्निः सर्वा देवताः प्रलवानादीभ्योपास्यति देवतास्तेव यज्ञस्य शिरः प्रतिदधाति अप्रतिशीर्णाग्रम् भवति एतत्पर्यश्चेषः अर्चिरसि शोचिरसीत्याह तेज एवास्मिन् ब्रह्मवर्चसम् दधाति सकम् वेदत्वमहागुम् असीत्याह महानिकेषः ब्रह्मवादिनो वदन्ति एवेवावदर्पिजः एतर्षपूर्णमासयोः अथ गता होता यजमानायाशिषो नाशास्त इति पुरस्तादासीत् खलु वा अन्यो यज्ञः उपरिष्टादासीरन्यः अनादृष्टा पुरस्तादिति यदेतानि यजोगिष्याः शीर्षद एव यज्ञस्य यजमान आशिषो वरुन्धे आयुः पुरस्तादाः प्रजाम् दक्षिणतः प्राणम् पश्चात् श्रोत्रमुत्तरतः विधृतिमुपरिष्टात्
तस्मै समीचो दधाति ईश्वरो वा एष दिशो नून्मदिशोः यन्दिशोऽनुं व्यास्थापयन्ति मनोरश्वासि भूरिपुत्रे धीमामभिमृशति इयं वै मनोरश्वा भूरिपुत्रा अस्यामेव प्रतिष्ठत्यनुन्मादाय सुप्रसदा मे भूयामाहिगुंसेरित्याहाहिगुंसायै चितस्थपरिचित इत्याह अपचितिमेवास्मिन् दधाति शिरो वा एतद्यज्ञस्य यत्प्रवर्ग्यः असौ खलु वा आदित्यः प्रवर्ग्यः तस्य मरुतो रश्मयः स्वाहा मरुद्भिः परिश्रयस्वेत्याह अमुमेवादित्यगौ रश्मिभिः पर्यूहति तस्मादसावादित्यो मुष्मिल्लोके रश्मिभिः पर्यूढः तस्माद्राजा विषावर्यूढः तस्माद्रामणीसुनादे पर्यूढः अग्ने सृष्टस्य यतः विगङ्गतम्भाक्षते यद्वैगङ्गताः परिधयो भवन्ति भा एवावरुन्धे द्वादश भवन्ति द्वादशमासाः संवत्सरः संवत्सरमेवावरुन्धे अस्ति त्रयोदशो मास इत्याह यत्रयोदशः परिधिर्भवति तेनैव त्रयोदशं मासमवरुन्धे अन्तरिक्षस्यान्तर्धिरसीत्याह व्यावृत्यै विवन्दवसस्रायत्वेत्युपरिष्टाद्धिरण्यमधिनिदधाति अमुष्या अनतिदाहाय अथो आभ्यामेवैनमुभयतः परिगृह्णाति अर्हन् विभर्षिसायकानि छन्देत्याह स्तौत्येवैनमेतते गायत्रमसि त्रैष्टुभमसि जागतमसीति सवित्राण्याधत्ते छन्दोभिरेवैनान्याधत्ते मधुमध्विति चूनोति प्राणो वै मधु प्राणमेव यजमाने दधाति त्रिः पर्यन्ति त्रिवृद्धिर्प्राणः त्रिः पर्यन्ति क्रियावृद्धियज्ञः अथो रक्षसामपहत्यै त्रिः पुनः पर्यन्ति षट्सम्पद्यन्ते षड्वा ऋतवः ऋतुष्वेव प्रतितिष्ठन्ति यो वै धर्मस्य प्रियान् तनुवमाक्रामति दुष्कर्मा वै स भवति एष हवास्य प्रियान् तनुवमाक्रामति यस्त्रिः परीत्य चतुर्थं वर्येति एतावं हवास्योऽग्रदेवो राजनिराचक्राम ततो वै स दुष्कर्मा भवत् तस्मात् त्रिः परीत्य न चतुर्थं वरीयात् आत्मनो गोपीठाय प्राणावीधवित्राणि अव्यतिषङ्गन्धोन्वन्ति प्राणानामव्यतिषङ्गाय नृत्यै विनिषद्यधोन्वन्ति दिक्ष्वेव प्रतिष्ठन्ति ऊर्ध्वन्धोन्वन्ति स्वर्गस्य लोकस्य समर्यै सर्वतो धोन्वन्ति तस्मादयगम् सर्वतः पवते अग्निष्वावसुभिः पुरस्ताद्रोचयतु गायत्रेण छन्दसेत्याह अग्निरेवैनम् वसुभिः पुरस्ताद्रोचयति गायत्रेण छन्दसा समार्जितो रोचयेत्याह आशिषमेवैतामाशास्ते इन्द्रस्त्वा रुद्रैर्दक्षिणतो रोचयतु त्रैष्टुभेन छन्दसेत्याह इन्द्र एवैनम् रुद्रैर्दक्षिणतो रोचयति त्रैष्टुभेन छन्दसा समारुचितो रोचयेत्याह आशिषमेवैतामाशास्ते वरुणस्तादित्यै पश्चाद्रोचयतु जागतेन छन्दसेत्याह वरुण एवैनमादित्यै पश्चाद्रोचयति जागतेन छन्दसा समार्जितो रोचयेत्याह आशिषमेवैतामाशास्ते युगानस्त्वामारुतो मरुद्भिरुत्तरतो रोचयत्वानुष्टुभेन छन्दसेत्याह युगान एवैनम् मारुतो मरुद्भिरुत्तरतो रोचयत्यानुष्टुभेन छन्दसा समारुचितो रोचयेत्याह आशिषमेवैतामाशास्ते
बृहस्पतित्वा विश्वैर्देवैरुपरिष्टाद्रोचयतु वाङ्गेन छन्दसेत्याह बृहस्पतिरेवैनं विश्वैर्देवैरुपरिष्टाद्रोचयति वाङ्गेन छन्दसा समारुचितो रोचयेत्याह आशिषमेवैयामानास्ते रोजिनोर्देव धर्मदेवेष्वसीत्याह रोजिनोऽकेन देवेषु रोजियाहं मनुष्येष्वित्याह रोचत एवैषमनुष्येषु सम्राट्धर्मरुचितस्त्वं देवेष्वायुष्मायुस्तेजस्वी ब्रह्मवर्चस्यसीत्याह रुचितोऽकेन देवेष्वायुष्मायुस्तेजस्वी ब्रह्मवर्चसी रुचितोऽहं मनुष्येष्वायुष्मायुस्तेजस्वी ब्रह्मवर्चसी भूयासमित्याह रुचित एवैष मनुष्येष्वायुष्मायुस्तेजस्वी ब्रह्मवर्चसी भवति ऋगधिरुचं मयि देहि मयुरित्याह आशिषमेवैतामाशास्ते तैर्यदेवैर्विदुर्भिर्लोचयित्वा विदितो धर्मैति प्रब्रूयात् अरोजुगोद्धर्यः स्यात् अरोजुगो यजमानः अथ यदेन मेतैर्विदुर्भिरोचयित्वा विदितो धर्मैति प्राह रोजुगोद्धर्यर्भवति रोजुगो यजमानः शिरो वा एतद्यज्ञस्य यत्प्रवर्ग्यः ग्रीवा उपसदः पुरस्तादुपसदां प्रवर्ग्यं प्रवृणक्ति ग्रीवास्येव यज्ञस्य शिरः प्रतिदधाति त्रिप्रवृणक्ति त्रय इमे लोकाः येभ्य एव लोकेभ्यो यज्ञस्य शिरोवरुन्धे षट्संवद्यन्ते षड्वा ऋतवः ऋतुभ्य एव यज्ञस्य शिरोवरुन्धे द्वादश कृत्वा प्रवृणक्ति द्वादशमासाः संवत्सरः संवत्सरादेव यज्ञस्य शिरोवरुन्धे चतुर्विंशतिः संवद्यन्ते चतुर्विंशतिरर्धमासाः अर्धमासेभ्य एव यज्ञस्य शिरोवरुन्धे अथो खलु सकृदेव प्रवृज्यः एकगुंहिशिरः अग्निष्टो मे प्रवृणक्ति एतावानुवै यज्ञः यावानग्निष्टोमः यावानेव यज्ञः तच्चशिरः प्रतिदधाति नोऽर्थे प्रवृञ्जाय प्रजा वै पशव उक्थानि यदुक्थे प्रवृञ्जाय प्रजां पशो नस्य निर्दहेत् विश्वजिति सर्वपृष्ठे प्रवृणक्ति पृष्ठानि वा अच्युतं जावयन्ति पृष्ठैरेवास्माच्युतं जावयित्वा वरुन्धे अपश्यन् गोपामित्याह प्राणो वै गोपाः प्राणमेव प्रजासु विजातयति अपश्यन् गोपामित्याह असौ वा आदित्यो गोपाः सहीमा प्रजा गोपायिति तमेव प्रजानां गोप्तारं कुरुते अनिपद्यमाननित्याः नष्टेष निपद्यते आजपराजपतिभिस्तरन्तमित्याह आजक्केशपराजपतिभिस्तरति स सध्रीचेस्तविषोचेर्वसान इत्याह सध्रीचेश्चकेशविषोचेत्यवसान प्रजा अभिविपश्यति आवरीवर्ति भुवनेष्वन्तरित्याह आर्केशवरीवर्ति भुवनेष्वन्तः अत्र प्रायीभ्यां मधुमाधूतीभ्यामित्याह वासन्तिका देवात्मारुकल्पयति समग्निरग्निना ददेत्याह ग्रीष्मा देवास्मारुकल्पयति शनस्तन्नो माहासी